ज्ञानश्रुतिभिः बहुत्रायणः बहुप्रियः मुखं प्रदष्टवतीव तत्र ज्ञानश्रुतिः इति राज्ञः नाम सः बहुदायी बहुवाक्यः आस इति वर्तते। पुत्रसंज्ञस्य पुत्रः पौत्रः तस्य अपत्यं पौत्रायणः इति। पुत्रसंज्ञः कश्चित् राजा तस्य पुत्रः पौत्रः तस्य अपत्यं पुमान् पौत्रायणः। सः श्रद्धा पुरस्सरं सर्वं दत्तवान्। श्रद्धापूर्वं देयम् अस्य इति श्रद्धादेयः बहुवन्नप्रदः इत्यर्थे बहुदायी इति प्रयुक्तं श्रुतौ। बहुपाक्यः नाम बहु अस्य देहे अन्नं वक्तव्यं वर्तते। सः बहुवन्नप्रदः बहु अन्नपाकः अत्र क्रियते चेत् तेन किं कर्तव्यं तस्य तावत् दानमेव किल कर्तव्यं तदेव अत्र उच्यते। सः धार्मिक अग्रेसरः तस्य धर्मेण अत्यन्तं प्रीतौ महात्मानौ ऋषि। अस्य ब्रह्मजिज्ञासा उत्पादनीया इति आशा आसीत् मुनिद्वयस्य। तदर्थं हंसरूपेण निशाकाले अविदूरे तौ गच्छतः। अयं राजा निशाकाले स्वस्य सौधे उपरि आसीत्। हंसरूपेण तौ मुनि गच्छतः। तत्र अन्यतरः इतरम् उवाच भो भोयि भल्लाक्ष जानश्रुतेः पौत्रायणस्य समं दिवा ज्योतिः आततं तन्मा प्रसंक्षीः तद् त्वा मा प्रधाक्षीत् इति। तत्र भो भोयि भल्लाक्ष भल्लाक्षः नाम हंसः। हे हंस जानश्रुतिः पौत्रायणः तस्य ज्योतिः दिवा समम् आततम्। दिवाकाले यथा ज्योतिः भवति तद्वत् जानश्रुतेः ज्योतिः इदानीम् आततं विस्तृतं व्याप्तं वर्तते। नाम अयं निशाकालः। निशाकालेऽपि दिवाकालसमम् अस्य ज्योतिः व्याप्तं वर्तते इति उक्तवान्। तदनु उक्तवान् सः ऋषिः तन्मा प्रसंक्षीः। तत्र प्रसक्तिः तव मा भूत्। तत्सम्बन्धः तव मा भूत्। तत्प्रसक्तः त्वं मा भूः इति। तत् त्वा मा प्रधाक्षीत्। तत् ज्योतिः त्वां प्रधाक्षीत् मा प्रधाक्षीत् न दहेत् इति। एवमस्ति किल नमामि योगे इति धातुरस्ति सूत्रमस्ति। तत्र माङि लुङ् सूत्रम् इति अस्ति। अतः किं भवति मा भूत् इत्येव भवति। मा अभूत् इति न भवति। तत्र अकारस्य लोपः भवति। अतीत आगमः अडागमः इत्युच्यते। तस्य लोपः भवति मां योगे। तत् मा प्रधाक्षीत् त्वां प्रदयेत् न प्रदयेत्। अतः तत्र न गच्छ इति एकः हंसः अन्यं हंसं ऋषिरूपेण अवादीत्। तदानीं जानश्रुतिप्रशंसारूपं वाक्यम् उपश्रुत्य परः हंसः प्रत्युवाच कं वरे येनमेतत् सन्तं सैक्वानम् इव रैकवार्थः कम उ अरे
ऊ नाम अवधारणे अरे हंस येनम एतत् संतम एतादृशम् अथवा कं संतम इति कं संतम सयुग्वानं रैक्वमिव अर्थ येनम एवं संतम एवं अन्वयः अरे कं संतम तद् शुद्धप्रकाशिकायां कं संतम इत्येव अस्ति कं संतम अरे ए हंस कं संतम येनम केन माहात्म्येन युक्तम येनम एतत् आत्थ प्रशंसावचनम् आत्थ ब्रवीषि प्रशंसावचनम् एतत् प्रशंसावचनम् आत्थ ब्रवीषि इदानीम् अन्वयः सम्यक् जातो वा पश्यतु तत् कं संतम् केन माहात्म्येन युक्तम् कं संतम् इत्यस्य केन माहात्म्येन युक्तम् इत्यर्थः अरे नाम संबोधनम् संबोधनमिति व्यापकधर्मः एकवचनं सम्बुद्धिः इति एकवचनस्थले सम्बुद्धिः इति व्यवहारः एकवचनान्तस्यापि सम्बोधनमिति व्यवहारः इष्यते संबोधने च इति किल प्रथमाविधायकं सूत्रम् अतः प्रथमान्तं पदं सर्वम् एकवचनं प्रथमान्तं पदं सर्वं सम्बोधनमिति वक्तुं शक्यते एकवचनान्तं चेत् सम्बुद्धिः इति परिभाषा कं संतं केन माहात्म्येन संतं येनं सयुग्वानं शकटमध्यस्थितं रैक्वमिव एतदर्थ एतत् प्रशंसावचनं ब्रवीषि तत्र आह धातु ब्रूञ् धातु किल आर्थ इति अस्ति तत्र द्विकर्मकत्वम् इष्टम् दुःख्याचि पचि इति गणने अयमपि धातुरस्ति एतत् प्रशंसावचनं सयुग्वानं रैक्वमिव एतत् सन्तम् आर्थ एतद्विषयकम् आर्थ ब्रवीषि इति अथवा तद्विषये आर्थ इति उच्यते विकर्मकत्वेन वक्तव्यमिति नास्ति विकर्मकत्वं ब्रवीषि इत्यस्य वक्तव्यं चेत् तत्र सम्बोध्यः अपि कर्म भवति अत्र तु रैक्वम् इव येनम् आर्थ राजा कर्म एतत् प्रशंसावचनं कर्म इत्युक्तौ तदानीं द्विकर्मकत्वं वक्तुं न शक्यते द्विकर्मकत्वं वक्तुं न शक्यते तर्हि किं वक्तव्यं मां प्रति अर्थ बहु मां प्रति अर्थ इत्युक्तौ एतत् येनम् इत्यस्ति किल तद्वयं द्विकर्मकत्वे न भवति अतः येनम् इत्यस्य किञ्चित् विपरी नामं कृत्वा अथवा एतत् इत्यस्य तु एवम् अर्थवर्णनं कर्तुं शक्यते एतत् इत्यस्य यद्यपि छान्दसत्वात् एतादृश प्रशंसावचनयुक्तम् इत्यर्थः रैक्वम् इव येनम् एतदार्थ एतादृश प्रशंसावचनयुक्तम् आर्थ कुत्रचित् गौणत्वं वक्तव्यम् तथा सति येनं राजानं सयुग्वानं रैक्वमिव प्रशंसावचनयुक्तम् आर्थ प्रशंसावचनयुक्तम् आर्थ इत्यस्य कोऽर्थः प्रशस्तम् आर्थ इत्यर्थः
शिष्यं पाठं ब्रवीति इत्यस्य किल अत्र तु कं प्रति वदति हंसं प्रति किल वदति तर्हि कथं प्रशंसावचनम् एकं कर्म राजा अपरं कर्म इति वक्तुं शक्यते राजानम् उद्दिश्य तु हंसः न वदति किल अपरं हंसं प्रति किल वदति द्विकर्मकत्वं तद्वारा वक्तुं न शक्यते अस्तु इदानीं कः अभिप्रायः सः रैक्वः शकटमध्यस्थितः सशकटः सैक्वानं सशकटः सः ब्रह्मज्ञः अयं तु ब्रह्मज्ञ एव नास्ति अस्य ज्योतिः मां तत्र प्रधयेत् इति भवता उच्यते इति निन्दा कृता सः ब्रह्मज्ञः रैक्वः एव लोके गुणवत्तरः महता धर्मेण संयुक्तस्यापि अस्य जानश्रुतेः अब्रह्मज्ञस्य को गुणः यद्गुणजनितं तेजः रैक्वतेजैव मां दहेदित्यर्थः इदम् अधिकरणम् एतदर्थमेव उच्यते भाष्यज्ञानम् अत्यन्तं मुख्यं ब्राह्मणस्य विशिष्य अस्माकं वैष्णवानाम् अत्यन्तं मुख्यम् तत्र इदमेव अधिकरणम् उच्यते प्रमाणतया उच्यते तत्र महाभागं स्वामिनः कंवरे एनमेतत्सन्तं रैक्वानं रैक्वम् इव रैक्वानमेव रैक्वम् आत्थ इति वाक्यमस्ति तद्वाक्यम् उक्त्वा भाष्यं नाधीतं भाष्यं न अयं ब्राह्मणोऽपि नास्ति वैष्णवोऽपि नास्ति इति उच्यते भाष्यं नाधीतम् इत्युक्त्वा तदानीम् इदमेव वाक्यतया उच्यते महाभागं स्वामिभिः इदम् अधिकरणं भाष्याध्ययनस्य माहात्म्यं ब्रवीति इति आचार्याणाम् अभिप्रायः तत्र तस्य कः गुणः अस्ति अब्रह्मज्ञस्य तद्गुणजनितं तेजः मां प्रदहेत् इति अन्यः हंसः उक्तवान् तदानीम् अन्यः हंसः पृष्टवान् कः रैक्वः राज्ञः कृते सर्वं बोधनीयं किल सैक्वानेव रैक्वम् इत्युक्तौ राजा कथं जानीयात् तेषाम् इच्छा तु किं भवति ब्रह्मज्ञानः अस्य भवेत् अतः सर्वमपि वदति लोके यत्किञ्चित् साधु अनुष्ठितं कर्म यच्च सर्वचेतनगतं विज्ञानं तदुभयं यदीय ज्ञानकर्मान्तर्भूतं स रैक्वः इति तदेव योरुकसं सयुग्वा रैक्व इति पृष्टम् यथा कृताय विजिताय अधरे अयाः संयति एवमेनं सर्वं तदभिसमेति यत्किञ्च प्रजाः साधु कुर्वन्ति इत्यस्य अनन्तरं यस्तद्वेद यत्सवेद समया यदुक्तः इति उभयोः वाक्ययोः अर्थं भाष्यकारः वदति लोके यत्किञ्चित् साधु अनुष्ठितं कर्म तदेव यथा कृताय विजिताय इत्यत्र यत्किञ्च प्रजाः साधु कुर्वन्ति तत्र किञ्च इति शब्दः सामस्त्यार्थकः यच्च किञ्चित् तस्मिन् दृश्यते श्रूयतेऽपि वा एतादृशस्थले किञ्च किञ्चित् यत्किञ्चित् इति तु समस्तार्थकं भवति कुत्रचित् यत्किञ्चित् शब्दः व्यक्तिविशेषपरोऽपि भवति परन्तु सामस्त्यार्थकः यत्किञ्चित् शब्दः बहु प्रसिद्धः विधिरसायने अप्यदीक्षितैः वेदान्तवाक्यं सर्वमपि तत्र प्रमाणत्वेन उक्तम् वेदान्तवाक्यं नाम उपनिषत्सूक्तवाक्यम् अत्र किम् उक्तमस्ति यत्किञ्च
प्रजाः साधुकुर्वन्ति इत्यनेन किमुक्तं यत्किञ्चित् साधु अनुष्ठितं प्रजाभिः वर्तते यच्च सर्वचेतनगतं विज्ञानम् इति तदुभयं यदीय ज्ञानकर्मान्तर्भूतं तस्य ज्ञाने अन्तर्भूतं सर्वेषां ज्ञानं तस्य कर्मणि अन्तर्भूतं सर्वेषां कर्म स रैक्वः इति तदानीम् अस्य मनसि बहु क्लेशः जातः ब्रह्मज्ञानं मम नास्ति इति कृत्वा आत्मनिन्दा क्रियते अतः एव रैक्वस्य प्रशंसा क्रियते इति जानश्रुतिः उपश्रुत्य तत्क्षणादेव क्षत्तारं रैक्वान्वेषणाय प्रेषयन् इति अस्ति यस्तद्वेद यत्सवेद इत्यस्य उपपादनं जिज्ञासाधिकरणे एव कृतमस्ति यः कश्चित् अयमर्थः स रैक्वः यद्वेद तदेव अन्योऽपि वेद यस्तद्वेद यः कश्चित् वेद तज्ज्ञातमेव अन्ये जानन्ति तज्ज्ञाने सर्वज्ञानम् अन्तर्गतम् इत्यर्थः समया यदुक्तः इति तादृशः सः रैक्वः मया एतेन सैक्वानमिव रैक्वमार्थ इत्यनेन उक्तः इति वेदान्ताचार्यैः तत्त्वटीकायाम् अस्य अर्थस्य प्रतिपादितत्वात् इति अत्र उपनिषद्भाष्यम् भगवता भाष्यकृता लोके यत्किञ्चित् साधु अनुष्ठितं कर्म यच्च सर्वचेतनगतं विज्ञानं तदुभयं यदीय ज्ञानकर्मान्तर्गतं स रैक्वः इति भगवता इति आहेति इति भाषितं भगवता यद्यपि व्यासाद्यैः लघुसिद्धान्ते आवृत्तिरथरूपदेशादित्यत्र यस्तद्वेद यः तद्वेद यः वेदिता यत् सः वेद यत् वेद्यं समया यदुक्तः सः वेदिता रैक्वः तद्वेद्यं ब्रह्म च उभयं मया उक्तमित्यर्थ उक्तं तदपि एतत् परमेव द्रष्टव्यं न तु प्रतीयमानार्थपरम् ज्ञातं वा इदं तु सूक्ष्मं जातम् अत्र यत् भाषितं भगवता तस्य अननुगुणता श्रुतप्रकाशिकायां लघुसिद्धान्ते वर्तते इति शङ्कितवती अत एव मया लघुभाष्यं पठितं यः तद्वेद यत् सः वेद वेदिता रैक्वः वेद्यं ब्रह्म च मया उक्तम् इति तत्र अर्थवर्णनं कृतम् अत्र भगवता किम् उक्तम् यत् सर्वचेतनगतं विज्ञानं तत्सर्वं रैक्वस्य ज्ञाने अन्तर्गतम् इति व्याख्यानं क्रियते अत्र उभयोर्विरोधः अस्ति किल इति चेत् अत्र यः अर्थः उक्तः तस्मिन् अर्थे श्रुतप्रकाशिका नेतव्या तत् प्रतीयमानार्थपरम् यस्तद्वेद यत्सवेदेति वाक्यात् प्राचीने यथाकृताय विजिताय अथ रेयाः संयन्ति एवमेनं सर्वं तदभिसमेति यत्किञ्च प्रजा साधुकुर्वन्ति इति वाक्ये ब्रह्मप्रसक्तेरेव अभावेन वेदिता वेद्यञ्च तव उपदिष्टमित्यर्थस्य असम्भवेन यस्तद्वेद यत्सवेदेति वाक्येन प्रतिपादन असम्भवात् भाष्यविरोधाच्चेति द्रष्टव्यम् अस्य वाक्यस्य प्रथमं किमस्ति यस्तद्वेद यत्सवेद इति वाक्यं तत् प्राचीनं वाक्यं किमस्ति यथा कृताय विजिताय अथ रेयाः संयन्ति एवं येनं सर्वं तदभिसमेति यत्किञ्च प्रजाः साधुकुर्वन्ति इति वाक्यमस्ति तत्र ब्रह्मप्रसक्तिः नास्ति तर्हि द्वितीयवाक्ये ब्रह्म कुतः आगतम् द्वितीयवाक्ये यत् सवेद समया यदुक्तः इत्यत्र यच्छब्देन ब्रह्म उक्तमस्ति टीकाकृद्भिः
तर्हि कथं तैः एवम् उक्तमस्ति इति चेत् कथञ्चित् टीकायाः अस्मिन् अर्थे समन्वयः कर्तव्यः इति उपनिषद्भाष्ये वर्तते। टीकायाः द्विधा नयनं कर्तुं शक्यते। लघुसिद्धान्ते एतादृश अर्थः अपेक्षितः इति कृत्वा टीकाकर्तृभिः तथा अर्थवर्णनं कृतम्। अस्तु, अपेक्षितमिति कृत्वा अर्थवर्णनं कथं सङ्गच्छते इति द्वितीयः प्रश्नः भवति। तदानीम् एवम् अस्माभिः वक्तव्यम्, अयम् अंशः अत्यन्तम् अपेक्षितः, अतः प्रकरणात् उत्कृष्य प्रकरणात् इदं वाक्यम् उत्कृष्य तदर्थपरतया व्याख्यानं कृतम्। यथा सन्ध्याधिकरणे जीवप्रकरणे सहिकर्ता इत्यस्य भगवत्परतया व्याख्यानं कृतम्। भगवत्परतया व्याख्यानं कुतः कृतम्? जीवप्रकरणमेतत् किल इति चेत् प्रकरणापेक्षया लिङ्गं बलीयः। तद्वत् अत्र उक्तः अर्थः सिद्धान्तस्य अत्यन्तम् अनुगुणः। वचनस्य सामर्थ्यम् अस्मिन्नेव अर्थे वर्तते इति कृत्वा एवम् अर्थवर्णनं व्यासार्यैः कृतम् इति वक्तुं शक्यते। अथवा प्रकरणम् अनुल्लङ्घ्य योऽर्थः भाष्यकृता अत्र वर्णितः तस्मिन् अर्थे नेतव्यः क्लेशेन। द्विधा गतिः अस्माभिः चिन्तयितुं शक्यते। तदेतद् हंसवचनं ब्रह्मज्ञानविधृतया इति। सः किं कृतवान्? क्षत्तारं रैक्व अन्वेषणाय प्रेषितवान्। सः क्षत्ता गत्वा आगतवान्। आगत्य रैक्वः तत्र अस्ति इति उक्तवान्। स्वयं रैक्वम् उपसन्नः गवां षट्शतं निष्कं नाम स्वर्णस्य परिमाणविशेषः, परिमाणविशेषयुक्तं स्वर्णं निष्कम् इत्युच्यते। अश्वतरीरथं नाम सः अश्वयुक्तरथं किं कुर्यात्? अश्वतरीयुक्तं रथं नाम भाषायां कोवेरु कळदे इति उच्यते। अश्वः नास्ति, सङ्कीर्णः अश्वः कोवेरु कळदे इति भाषायाम् उच्यते। तद्रथमपि दत्त्वा अनुमयेतां भगवो देवतां शाधि यां देवताम् उपास्ये इत्युक्तवान्। तदुपास्यां परां देवतां मम अनुशाधि इत्युक्तवान्। तदुपास्यां परां देवतां मम अनुशाधि ब्रूहि इत्युक्तवान्। सः रैक्वः स्वयोगमहिम्ना लोकत्रयं जानाति। ज्ञानश्रुतिः ब्रह्मज्ञानविधुरतया हंसैः कृतम् अनादरवचनं श्रुत्वा शोकाविष्टः सन् ब्रह्मजिज्ञासया उद्युक्तः अत्र आगतः इति जानाति। ज्ञात्वा अस्य ब्रह्मविद्या योग्यताम् अभिज्ञाय, अस्य ब्रह्मविद्यायां योग्यता अस्ति, अतः स्वयमेव आगतवान्। इदं सर्वं ज्ञानश्रुतिवृत्तान्तकथनमस्ति किल, एतत् सर्वं सम्यक् द्रष्टव्यम्। अस्माकं सिद्धान्ते सम्प्रदाये अत्यन्तम् अपेक्षितम्। ज्ञानश्रुतिसिद्धान्तः अस्माकम् अत्यन्तम् अपेक्षितः। यः तत्र ब्रह्मविद्यायाम् अनुद्युक्तः अस्ति तस्मै वेदान्तप्रवचनं न कर्तव्यम्। वयं तूष्णीं भवामः इति कृत्वा वेदान्तप्रवचनं क्रियते चेत् दोषाय भवति। अनुद्युक्ताय इदं ते नातपुस्काय नाभुस्काय कदाचन न च अश्रूषवे इति भगवता भणितम्। तत्र पश्यतु, सः स्वयं श्रद्धया आगतः, अतः अस्य ब्रह्मज्ञानयोग्यता अस्ति इति ज्ञातम्।
परन्तु अयं चिरकालसेवादिकं न करिष्यति। केवलं द्रव्यप्रदानं कृत्वा शुश्रूषमाणः अस्ति, श्रोतुमिच्छति। अस्य यद् द्रव्यदानमस्ति बहु स्वल्पं, गवां 600 निष्कम्, अस्य तु बहु स्वल्पम्। एतद्दानेन अस्य तु शुश्रूषा व्यक्ता न भविष्यति। किं भवति, न च शुश्रूषवे इत्यस्ति किल। शुश्रूषा इति शब्दस्य श्रोतुमिच्छा इत्यर्थः लक्षणया तत्र परिचर्यापि अर्थः। अयं परिचर्यां तु न करिष्यति, धनं ददाति। एतद्धनं तु तस्य जिज्ञासां न प्रतिपादयति। सः अस्य यावच्छक्तिप्रदानेन ब्रह्मविद्या प्रतिष्ठिता भवति। अयं यावच्छक्तिप्रदानं न करोति, अतः अस्य ब्रह्मविद्या प्रतिष्ठिता न भवति। शुश्रूषा कर्तव्या, शुश्रूषां तु अयं न करिष्यति, परिचर्यां तु न करिष्यति। तर्हि द्रव्यदानं यत् करोति तत् पर्याप्तं न भवति ब्रह्मविद्या प्रतिष्ठार्थं। तर्हि किमर्थं सः वदति नैव चेत् अस्ति तत्रापि अनुजिगृक्षा, तस्य ब्रह्मविद्या प्रतिष्ठिता भवतु। कदा प्रतिष्ठिता भवति? यावच्छक्ति द्रव्यप्रदाने प्रतिष्ठिता भवति इति तम् अनुगृह्णन्। तत्र स्वारस्यं, तस्य किमपि आशा नास्ति। रैकः इतोपि बहु दद्यादयम्, इतोपि बहु दद्यात्, तेन तु वस्त्रं दुकूलस्य दत्तम्, इदं पर्याप्तं न भवति, अन्यत् एकं दीयताम् इति तथा तस्य भवति स्वार्थ अपेक्षा कापि नास्ति। अस्य ब्रह्मविद्यायाः प्रतिष्ठा अपेक्षिता इति कृत्वा सः किं कृतवान्? अयं तु शोकाविष्टत्वम् एव उपदेशयोग्यता ख्यापकम्। तत् शूद्रशब्देन ज्ञापयति। शूद्र इत्यस्य कोऽर्थः? शोकाश्रयः इत्यर्थः, शोकाविष्टः इत्यर्थः। किमर्थं शूद्रशब्दः तत्र प्रयुक्तः? शोकः अस्य अस्ति इति ज्ञापनीयम्। अयं शोकः कीदृशः? ब्रह्मविद्या ग्रहणे योग्यता वर्तते। सा योग्यता शोकरूपा अस्य अस्ति इति ज्ञापयितुं शूद्र इति उक्तवान्। आहहारेत्वा शूद्र तवैव सह गोभिरस्तु इति। सह गोभिः अयं रथः तवैव अस्तु। अस्य उपनिषद्वाक्यस्य अर्थवर्णनं किञ्चित् श्रद्धया ग्राह्यम्। अत्र रथः इति भाष्ये वर्तते, अस्ति किल। गोभिः सह रथ, अयं रथः तवैव अस्तु इति किल व्याख्यानं। रथशब्दः कुत्र अस्ति? अत्र यित्वा इत्यस्ति किल। यित्वा इति रथवाचकः शब्दः। यित्वा इति रथवाचकः शब्दः। नैतावता मह्यं दत्तेन ब्रह्मजिज्ञासया शोकाविष्टस्य तव ब्रह्मविद्या प्रतिष्ठिता भवति इत्यर्थः। गोभिः सह रथः तवैव अस्तु, तमेव स्वीकृत्य गच्छ इति। अत्र उपनिषत्पुस्तके हारे त्वा इत्यस्ति, तथा मुद्रणं न कर्तव्यम्। हारे त्वा
इत्वा इति शब्दः रथे प्रयुज्यते। अत्र उपनिषद्भाष्यमेवं वर्तते, हारे त्वा इति एकं पदम्। हारसहितः रथः तवैव अस्तु अह इति अव्ययम्। अह इति अव्ययम् हारे त्वा हारसहितः इत्वा रथः गोभिः सह तवैव भवतु इति। सः जानश्रुतिः किं कृतवान्, भूयः पुनः अपि स्वशक्ति अनुगुणमेव गवादिकं धनं कन्याञ्च प्रदाय उपससाद। इतोपि धनम् अधिकं कन्याञ्च दत्तवान्। कन्यां कश्चित् ददाति चेत् तस्य वस्तुतः शुश्रूषा अस्ति इति किल अर्थः। तदेव रैक्वः पुनरपि तस्य योग्यतामेव ख्यापयन् शूद्रशब्देन आमन्त्र्य तस्य योग्यतां पुनरपि ख्यापयितुं शूद्रशब्दं प्रयुक्तवान् रैक्वः। आजहारे मा शूद्र अनेनैव मुखेन आलापयिष्यथा। ततः आह इति शब्दः अनन्तरार्थके अव्ययमिति भाति। सः किं जानश्रुति पौत्रायणः सहस्रं गवाम् निष्कम् अश्वतरीरथम् दुहितरं तदादाय प्रतिचक्रमे तम्भ अभ्युवाद रैक्पदम् सहसं गवामयं निष्कः अयम् अश्वतरीरथः इयं च जाया अयं ग्रामः अयमस्मिन्नास्ते इति उक्तवान्। तत्र कन्यां दत्त्वा आवासार्थं ग्राममपि दत्तवान् रैक्वस्य कृते। तदानीम् आजहार इमाः शूद्र अनेनैव मुखेन आलापयिष्यथाः इति। इमाः शूद्र यत् भवता दक्षिणारूपेण आनीतं सर्वम् आनय, अनेनैव मुखेन एतत् मुखेन आलापयिष्यथाः त्वं तत् ब्रह्मविद्यां गृहाण इति अर्थः। तदेव इमानि धनानि शक्ति अनुगुणानि आजहर्थ अनेनैव द्वारेण चिरसेवया विनापि मां तदभिलिषितं ब्रह्मोपदेश रूपवाक्यम् आलापयिष्यसि। मां तदभिलिषितं ब्रह्मोपदेश रूपवाक्यम् आलापयिष्यथाः इत्यस्य आलापयिष्यसि इति व्याख्यानं कृतं। तत्र भवान् वाचयिष्यसि इत्यर्थः। वाचय त्वं वाचय इत्यर्थः। वद इति मया अर्थवर्णनं कृतः नास्ति, वाचय इति अर्थः। मद्वारा वाचय। ब्रह्मोपदेशत्वया पृष्टः, ब्रह्मोपदेशं शृणु इत्यर्थे। अत्र शूद्रशब्देन विद्योपदेशयोग्यताख्यापनार्थं श्लोकः सूचितः, न तु चतुर्थवर्णत्वं जातं। क्षत्रियत्वगतैश्च बहुदायी बहुपाक्यः। बहुदायी इत्यनेन दानपतित्वम् उक्तम्। बहुपाक्यः इत्यनेन सर्वत एवमे अन्नमत्स्यन्ति। सर्वेषु दिशाप्रदेशेषु अन्नमत्स्यन्ति इति कथनेन बहुतरपक्वान्नप्रदायित्वं प्रतीयते। सः सञ्जिहान एव क्षत्तारमुवाच। क्षत्रुप्रेषणलिङ्गम् अस्ति। झटित्येव सः क्षत्तारं प्रेषितवान्। कुत्र सः रैक्वः अस्ति ज्ञात्वा आगच्छ इति। अनन्तरं बहु ग्रामप्रदानं कृतवान्। बहुग्रामप्रदानम् अनेन किं जनपद आधिपत्यं ज्ञायते। इदानीं वयं इमं ग्रामं त्वं स्वीकुरु इति वक्तुं शक्नुमः वा? वयं शक्नुमः। वचनं फलवत् न भवति किल। स तु वदति इत्युक्तौ सः कस्यचित् जनपदस्य अधिपतिरेव भविष्यति। एवञ्च क्षत्रियत्वप्रतीतेश्च न चतुर्थवर्णत्वम्।
इतः परम् उत्तरत्र चैतरथेन लिङ्गात् इति सूत्रम्। तदेव उपक्रमगत आख्यायिकायां क्षत्रियत्वप्रतीतिः उक्ता। उपसंहारगत आख्यायिकायामपि क्षत्रियत्वमस्य प्रतीयते। उपक्रमगत आख्यायिकायां क्षत्रियत्वं प्रतीयते इत्युक्तम्। उपसंहारगत आख्यायिकायामपि क्षत्रियत्वं प्रतीयते इत्युच्यते। उत्तरत्र चैतरथेन लिङ्गात्। शाङ्करभाष्ये क्षत्रियत्वगतेश्च उत्तरत्र चैतरथेन लिङ्गात् इति एकं सूत्रम्। अस्माकं तु भिन्नसूत्रं। तत्र स्वारस्यमपि अस्ति। उपक्रमे तत्र क्षत्रियत्वलिङ्गम् उक्तम्, इदानीम् उपसंहारे क्षत्रियत्वलिङ्गम् उक्तम्। सूत्रद्वयस्य तु सार्थक्यं वर्तते। इदं सूत्रं कठिनं वर्तते, सावधानं श्रूयताम्। अयं जानश्रुतिः ब्रह्मविद्यां स्वीकरोति। अत्र जानश्रुतेः ब्रह्मविद्योपदेशः अस्मिन् प्रकरणे वर्तते। अस्याः ब्रह्मविद्यायाः सम्वर्गविद्या इति नाम। तत्र अभिप्रदारी इति कश्चित् वर्तते। अभिप्रदारी इति उत्तरत्र कीर्त्यमानः सः चैत्ररथः, सः क्षत्रियः। सः उत्तरत्र अभिप्रदारी नाम्ना चैत्ररथेन क्षत्रियेण कीर्त्यमानेन अस्य जानश्रुतेः क्षत्रियत्वं गम्यते। तत्र चैत्ररथः अभिप्रदारी नामकः उत्तरत्र कीर्त्यमानः क्षत्रियः। अतः अयमपि जानश्रुतिः क्षत्रिय एव इति। उत्तरत्र कश्चित् क्षत्रियः उक्तश्च अयमपि क्षत्रियः इति को निर्बन्धः? तत्र वदति उत्तरत्र चैत्ररथेन, उत्तरत्र कीर्त्यमानेन चैत्ररथेन अस्य क्षत्रियत्वं लभ्यते, गम्यते। भाष्यकारः पृच्छति, अस्मिन् प्रकरणे उत्तरत्र कश्चित् क्षत्रियः उक्तः इति कृत्वा तस्मिन् प्रकरणे उक्ताः पूर्वमुक्ताः सर्वेपि क्षत्रियाः इति कथं चेत्, अतः शौनकं च कापेयम् अभिप्रतारिणं च काक्षसेनिं परिविश्यमाणो ब्रह्मचारी विभिक्षे। तत्र शौनकः, कापेयः, अभिप्रतारी, काक्षसेनी। उपनिषदः रीतिः। नाम्नः कथनकाले पौत्रायणः, वैश्वानराधिकरणे पश्यतु, सर्वत्र विषये पूर्वं परतो तत्र दाल्भ्यः इत्यादिकम् उक्तं किल। तस्य तु तेषां पूर्वसन्ततिः उक्ता वर्तते। अत्र काक्षसेनिः, कक्षसेनस्य अपत्यं पुमान् काक्षसेनिः अभिप्रतारी। शौनकः कापेयः, कापेयः कपिवंशोद्भवः। द्वौ परिविश्यमाणौ, इमौ द्वावपि परिविश्यमाणौ आस्ताम्। तत्र ब्रह्मचारी विभिक्षे। तदानीम् अनन्तरं ब्रह्मचारिन् नेदोपास्महे इत्यनेन तत्र कापेयः अभिप्रतारी, कापेयः शौनकः, अभिप्रतारी काक्षसनिः क्षत्रियः। द्वयोः भिक्षमाणः ब्रह्मचारी, एतेषां त्रयाणां सम्वर्गविद्यायां सम्बन्धः प्रतीयते। अभिप्रतारी क्षत्रियः, इतरौ तु ब्राह्मणौ। शौनकः ब्राह्मणः, ब्रह्मचारी ब्राह्मणः। अनेन किं ज्ञायते चेत् अस्यां विद्यायां ब्राह्मणस्य सम्बन्धः वर्तते। तदितरेषु वर्णेषु सम्बन्धः कस्यचित् भवति चेत् क्षत्रियस्य एव भवति, न शूद्रस्य। तत्र पश्यतु, अस्यां विद्यायां ब्राह्मणः क्षत्रियश्च सम्बद्धौ। अस्यां संवर्गविद्यायां ब्राह्मणापेक्षया अन्यः सम्बद्धश्चेत् अन्यवर्णः कश्चित् जनः सम्बद्धश्चेत् सः क्षत्रिय एव।
अभिप्रतारी क्षत्रियः एवञ्च जानश्रुतिः अपि ब्राह्मणस्य अथवा क्षत्रियस्य अस्यां विद्यायां ब्राह्मणस्य सम्बन्धः वर्तते, तद्व्यतिरिक्तस्य सम्बन्धश्चेत् क्षत्रियस्यैव सम्बन्धः वर्तते। जानश्रुतिः तर्हि ब्राह्मणक्षत्रिययोः अन्यतरस्य सः ब्राह्मणः नास्ति इति स्पष्टं जातम्। क्षत्रियत्वगतेश्च इति उपक्रमेण ज्ञातम्। इदानीं प्रश्नः, अभिप्रतारी चैत्ररथः सः क्षत्रियः इति कुत्र उक्तम्? अभिप्रतारी क्षत्रियः सम्यक् द्रष्टव्यम्। अस्मिन् प्रकरणे ब्राह्मणक्षत्रिययोरेव निर्देशः वर्तते। इदानीं जानश्रुतिशब्दः सन्देहास्पदं वर्तते। जानश्रुतिशब्दः क्षत्रियपरो वा शूद्रपरो वा इति सन्देहः वर्तते। अस्मिन् प्रकरणे विद्यमानाः अन्ये सर्वेपि शूद्रभिन्ना एव। जानश्रुतिः क्षत्रियः इति उक्तम्। इदानीं प्रश्नः क्रियते, अभिप्रतारी क्षत्रियः इति कथं ज्ञायते? अभिप्रतारी चैत्ररथः इति कथं ज्ञायते इति चेत्, लिङ्गात् इत्यस्य व्याख्यानम्। आसः शौनकञ्च कापेयम् अभिप्रतारिणञ्च काक्षसेनिम्। काक्षसनिम् इत्यस्ति पूर्वं, काक्षसेनिम्। काक्षसेनस्य अपत्यं काक्षसेनि, ईनि प्रत्ययः, अपत्यार्थे ईनि, दाशरथिः। तत्र अभिप्रतारिणः कापेयसहचार्यात् लिङ्गात् अस्य अभिप्रतारिणः कापेयसम्बन्धः प्रतीयते। पश्यन्तु, लिङ्गात् अभिप्रतारी क्षत्रियः सः चैत्ररथः इति कथं ज्ञायते चेत्, कापेयं शौनकञ्च कापेयम् अभिप्रतारिणं च काक्षसेनिम् इत्यस्ति किल। तर्हि परिविश्यमाणो ब्रह्मचारी विभिक्षे इत्यत्र तस्य कापेयसम्बन्धः ज्ञायते। ज्ञायते वा? कापेयसम्बन्धः ज्ञायते। अन्यत्र एतेन वै चित्ररथं कापेयः अयाजयन् इति कापेयसम्बन्धी चैत्ररथः इति ज्ञायते। चैत्ररथः चित्ररथः इति ज्ञायते। पश्यतु, कापेयसम्बन्धी चित्ररथः इति अन्यत्र ज्ञातम्, अत्र कापेयसम्बन्धी अभिप्रतारी इति ज्ञातम्। तर्हि कापेयसम्बन्धित्वात् धर्मात् अभिप्रतारी चैत्ररथः। कापेयसम्बन्धिनः चैत्ररथत्वम् अन्यत्र ज्ञातम्। कापेयसम्बन्धी चैत्ररथः कश्चित् अन्यत्र श्रुतः, अत्र कापेयसम्बन्धी अभिप्रतारी श्रुतः। तर्हि कापेयसम्बन्धित्वात् भेदोः अभिप्रतारी चैत्ररथयोरभेदः। तथा चैत्ररथस्य क्षत्रियत्वं, तस्मात् चैत्ररथीनाम् एकः क्षत्रपतिरजायत इति। चैत्ररथस्य क्षत्रियत्वं ज्ञायते। चैत्ररथस्य क्षत्रियत्वं कुत्र ज्ञातम्? तस्मात् चैत्ररथीनाम् एकः क्षत्रपतिरजायत इत्यर्थः। चैत्रपतीनां मध्ये एकः क्षत्रपतिः जातः। अतः अभिप्रतारिणः चैत्ररथत्वं क्षत्रियत्वञ्च गम्यते। एतावता किम् आगतम्? उत्तरत्र अभिप्रतारी नाम क्षत्रियः श्रुतः इति हेतोः जानश्रुतिरपि क्षत्रियः इति एकः अर्थः सूत्रे। लिङ्गात् अस्ति। उत्तरत्र सः श्रूयमाणः भवतु अभिप्रतारी क्षत्रियः इति केन प्रमाणेन ज्ञातम्? अभिप्रतारी चैत्ररथः इति केन प्रमाणेन ज्ञातम् चेत्, अस्मिन् प्रकरणे ब्राह्मणापेक्षया भिन्नः क्षत्रियः एव श्रुतः, शूद्रः न श्रुतः इत्युक्तम्। तत्र प्रश्नः, अभिप्रतारी क्षत्रियः इति कथं ज्ञातम्?
अभिप्रतारी क्षत्रियः इति कथं ज्ञातव्यम् इति प्रश्नः तिष्ठति। तत्र कापेयसम्बन्धः अत्र अभिप्रतारिणः श्रुतः। कापेयसम्बन्धः चैत्ररथस्य चित्ररथस्य श्रुतः वर्तते। एवञ्च चित्ररथः अभिप्रतारी च एकः। अयञ्च अभिप्रतारी क्षत्रपतिरजायत चैत्ररथीनाम् एकः क्षत्रपतिरजायत इति ताण्ड्यब्राह्मणवाक्यात् क्षत्रियः इति ज्ञायते। एवञ्च लिङ्गात् अभिप्रतारिणः चैत्ररथत्वं क्षत्रियत्वं च ज्ञायते इति सूत्रार्थः। ज्ञातं वा? लिङ्गं तु क्षत्रपतिजनकत्वं। लिङ्गं कापेयसहचारः। कापेयसहचारः अत्र अभिप्रतारिणः श्रुतः। कापेयसहचारः चैत्ररथस्य श्रुतः। अतः चैत्ररथः अभिप्रतारी च एकः। एवञ्च अभिप्रतारिणः चैत्ररथत्वं लब्धम्। अभिप्रतारिणः क्षत्रियत्वं कथं लब्धम् चेत् चैत्ररथस्य क्षत्रियत्वम् अन्येन वाक्येन उक्तम्। अभिप्रतारिणः चैत्ररथत्वं प्रथमं सम्पादनीयम्। चित्ररथीनाम् एकः क्षत्रपतिरजायत इत्यनेन चैत्ररथस्य क्षत्रियत्वं तु लब्धम्। एवञ्च अभिप्रतारिणः क्षत्रियत्वं लब्धम्। अभिप्रतारिणः चैत्ररथत्वं प्रथमतः साधनीयम्। चैत्ररथस्य च क्षत्रियत्वम् अन्येन वाक्येन लभ्यते चेत् अभिप्रतारिणः क्षत्रियत्वं लभ्यते। तेन किम् आयाति अस्मिन् प्रकरणे यदि ब्राह्मण व्यतिरिक्तस्य निर्देशः वर्तते, कस्य निर्देशः अस्ति? क्षत्रियस्यैव निर्देशः अस्ति। चैत्ररथत्वं क्षत्रियत्वं च गम्यते। एवं न्यायविरोधिनि शूद्रस्य अधिकारे लिङ्गं नोपलभ्यते इत्युक्तम्। इदानीं न्यायसिद्धः शूद्रस्य अधिकारः श्रुतिस्मृतिभिः अनुगृह्यते इति। तत्र शूद्राधिकारः न्यायविरोधी। तस्मिन् शूद्राधिकारे लिङ्गं किमपि नोपलभ्यते इति एतावत्पर्यन्तम् उक्तम्। इदानीं न्यायसिद्धः यः शूद्रस्य अधिकारः सः श्रुतिस्मृतिभिः अनुगृह्यते इत्युच्यते। संस्कारपरामर्शात् तदभावाभिलाभाच्च इति सूत्रम्। सः ब्रह्मविद्या उपदेशप्रदेशः वर्तते किल, तत्र उपनयनसंस्कारः परामर्श्यते। उपत्वानिष्ये उपत्वानिन्ये इत्यस्ति। तत्र उपत्वानिष्ये इत्यस्य त्वाम् अहम् उपनेष्ये इत्यर्थः। उपनयनं करोमि किल, उपनयनसंस्कारः। अत एव उच्यते इदमपि अत्र बलमस्ति ब्रह्मविद्यायाः वैशिष्ट्ये। ब्रह्मविद्या सदृशं किमपि नास्ति। तत्र उपनयनम् उक्तमस्ति। अत एव ब्रह्मविद्यायाः उपदेशकः यः आचार्यः सः सर्वोत्तमः आचार्यः इति सिद्धान्ते उच्यते। यथा उपनयनं तत्र उक्तं, यथा गायत्र्याः उपदेष्टा आचार्यः, तद्वदेव ब्रह्मविद्यायाः उपदेष्टा आचार्यः। अत एव प्राचीनकाले एवं कृतमासीत्। ब्रह्मविद्यायाः उपदेष्टा यः आचार्यः स च रहस्यत्रयस्य उपदेष्टा यः आचार्यः स च उभावपि अभिन्नो प्रायः भवेताम्। अतः तिरुमन्त्रं तावत् सर्वोत्कृष्टमन्त्रः, सर्वम् अष्टाक्षरान्तस्थम् इति सर्वोत्कृष्टः मन्त्रः। तस्य उपदेष्टैव ब्रह्मविद्यायाः उपदेष्टा भवति चेत् तर्हि आनुकूल्यं भवति। सिद्धान्ते तावत् रहस्यत्रयस्य यः उपदेष्टा स एव सर्वश्रेष्ठः आचार्यः। परन्तु उपनिषद्रीत्या
तावत् ब्रह्मविद्यायाः उपनयनम् उक्तमस्ति। उपत्वानेष्ये कम्भ उपनिन्ये इत्यपि अस्ति। शूद्रस्य उपनयनादिसंस्काराभावः अभिलप्यते संस्कारपरामर्शात्, उपनयनसंस्कारस्य परामर्शात्। किञ्च शूद्रस्य उपनयनं नास्ति इत्यपि उच्यते। न शूद्रे पातकं किञ्चित् न च संस्कारमर्हति। चतुर्थो वर्णः एकजातिः। एकजातिर्नाम एकजननाश्रयः। वयं तु द्विजन्मानः, तद्वितीयं जन्म तद्यस्मात् स आचार्यः इति दोनों सूत्रं किल। चतुर्थो वर्णः एकजातिः न संस्कारमर्हति, उपनयन संस्कारमर्हति। तदभाव अभिलापाच्च इत्यादिषु। न शूद्रे पातकं किञ्चित् न च अशूद्रे पातकं किञ्चित् न च संस्कारमर्हति इत्युक्तौ अस्माभिः केचन नियमाः परिपाल्यन्ते किल, ते नियमाः शूद्रे न सन्ति। अभक्ष्यभक्षण अभोज्यभोजन अपान्तेयसहभोजनादिकम् अस्माकं निषिद्धं वर्तते। शूद्राणां तथा नास्ति, तथा क्रियते चेत् दोषः। तदभावनिर्धारणे च प्रवृत्तेः नैतत् ब्राह्मणः विभक्तोऽर्हति। समिधं सौम्य आहार इति सत्यकाम जाबालप्रकरणे सः सत्यकामः गुरोः सविधे गतवान्। उपनिषत् कथा भवद्भिः ज्ञाता इति मन्ये। तस्य गुरुः पृष्टवान् तव किं गोत्रम् इति पृष्टवान्। स तु नोक्तवान् मातुः सविधे दृष्ट्वा आगच्छामि इति उक्तवान्। मातरम् अपृच्छत्। माता उक्तवती अहं तावत् तव पितुः सविधे अहम् आसम्। तस्मिन् समये अहं गृहे पाकादिकार्येषु अहं तत्र अत्यन्तं रक्तः। पाकादिकार्ये अहम् अत्यन्तं रक्तः अहम् आसम्। नैतत् अब्राह्मणः विवक्तुमर्हति। भवान् सत्यम् अब्रवीहि, त्वं सत्यम् अब्रवीहि। गोत्रं न ज्ञायते, माता न जानाति त्वया उक्तम्। अतः समिधं सौम्य आहार इति जाबालस्य शूद्रत्वाभावनिर्धारणे सत्येव विद्योपदेशप्रवृत्तिः। अतः शूद्रस्य अधिकारः नास्ति। तदभावनिर्धारणे च प्रवृत्तिः। श्रवणाध्ययनार्थप्रतिषेधात् श्रवणत्र शूद्रस्य वेदश्रवणं तदध्ययनं तदर्थ अनुष्ठानानि प्रतिषिध्यन्ते। श्रवण अध्ययन अर्थप्रतिषेधात् अर्थशब्देन तदर्थ अनुष्ठानं, तदर्थस्य यदनुष्ठानं अर्थशब्देन उच्यते। वद्युहवा एतत् श्मशानं यत् शूद्रः। शूद्रः तावत् पादवत् श्मशानं। श्मशानस्य पादः नास्ति, शूद्रस्य पादौ स्तः। अतः पादविशिष्टं श्मशानं शूद्रः। तस्मात् शूद्रसमीपे नाध्येतव्यम्। श्रवणनिषेधः क्रियते। तस्मात् शूद्रः बहुपशुः अयज्ञीयः। बहुपशुः नाम पशुसदृशः इत्यर्थः। अयज्ञीयः यज्ञ अनर्हः अर्थप्रतिषेधः। अनुपशिण्वतः अध्ययन तदर्थ ज्ञान तदर्थ अनुष्ठानानि न सम्भवन्ति। वेदमेव न शृणोति चेत् वेदाध्ययनं कथं भवति, तदर्थज्ञानं कथं भवति, तदर्थानुष्ठानं कथं भवति। अतः तान्यपि प्रतिषिद्धान्येव इति। अर्थशब्दस्य अर्थज्ञानम् इति अर्थवर्णनमपि कर्तुं शक्यते। अर्थज्ञानं तत्पूर्वक अनुष्ठानम् इत्यपि अर्थवर्णनं कर्तुं शक्यते। अथवा अर्थशब्दस्य अर्थानुष्ठानम् इत्यपि अर्थवर्णनं कर्तुं शक्यते। स्मृतेश्च स्मर्यते च श्रवणादिनिषेधः।
श्रवणादिनिषेधः स्मर्यते एवं हास्य वेदमुपशृण्वतः यः अथ हास्य वेदमुपशृण्वतः वेदं यः शृणोति उपशृण्वतः न पार्श्वे स्थित्वा यः शृणोति त्रपु जतुभ्यां श्रोत्र प्रतिपूर्णम् त्रपु जतु जतु त्रपु इति अस्ति किल त्रपु जतु इति तत्र पदार्थविशेषः यस्य अग्निना तापः क्रियते चेत् द्रवत्वं भवति अत्यन्तम् उष्णं भवति तेन श्रोत्रस्य प्रतिपूर्णं कर्तव्यं यदि शूद्रः शृणोति उदाहरणे जिह्वाच्छेदः यदि वेदं वदति तर्हि जिह्वाच्छेदकार्यः धारणमेव करोति इति वदिता तदानीं शरीरभेदः कर्तव्यः इति न चास्त्य उपदिशेत् धर्मं न चास्त्य व्रतमादिशेत् इति मनुस्मृतिः अतः शूद्रस्य अनधिकारः इति सिद्धम् अस्मिन् अधिकरणे तत्र परेषां शाङ्कराणाम् अनौचित्यम् अस्मिन् अधिकरणे शाङ्कराणां यद् व्याख्यानं तत्र अनौचित्यं भाष्यकारः ब्रवीति एतु इत्यादिना